वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। प्रेम से बोलिए प्रथम पूज्य भगवान गणेश की जय। भगवान श्री गणेश समृद्धि, बुद्धि और सफलता देने वाले, जीवन से बाधाओं को दूर करने वाले देवता हैं। गणेश जी भक्तों पर प्रसन्न होकर उनके दुखों को दूर करते हैं और सभी मनोरथों को पूर्ण करते हैं। भगवान गणेश स्वयं रिद्धि सिद्धि के दाता और शुभ लाभ के प्रदाता हैं। यदि वह प्रसन्न हो जाएं, तो अपने भक्तों की बाधा, संकट, रोग, दोष तथा दरिद्रता को दूर कर देते हैं। श्री रिद्धि सिद्धि स्तोत्र। कामेश्वरीं महालक्ष्मीं ब्रह्मांड वशीकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यति भानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां। सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रदस्थितां दुर्गारूपधरां देवीं दैत्यदर्पविनाशिनीं मूषकवानारूढां सिंहवाहनसंयुतां रिद्धिसिद्धिमहादेवी पूर्णसौभाग्यं देहि मे। कामेश्वरीं महालक्ष्मीं ब्रह्माण्डवशीकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यति भानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां। सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रदस्थितां दुर्गारूपधरां देवीं दैत्यदर्पविनाशिनीं मूषकवानारूढां सिंहवाहनसंयुतां रिद्धिसिद्धिमहादेवी पूर्णसौभाग्यं देहि मे। कामेश्वरीं महालक्ष्मीं ब्रह्माण्डवशीकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यति भानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां। सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रदस्थितां दुर्गारूपधरां देवीं दैत्यदर्पविनाशिनीं मूषकवानारूढां सिंहवाहनसंयुतां रिद्धिसिद्धिमहादेवी पूर्णसौभाग्यं देहि मे। कामेश्वरीं महालक्ष्मीं ब्रह्माण्डवशीकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यति भानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां। सिद्धिरूपेण देवी त्वां
विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रदस्थितां दुर्गारूपधरां देवीं दैत्यदर्पविनाशिनीं मूषकवानारूढां सिंहवाहनसंयुतां रिद्धिसिद्धिमहादेवी पूर्णसौभाग्यं देहि मे। कामेश्वरीं महालक्ष्मीं ब्रह्माण्डवशिकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यतिभानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रदस्थितां दुर्गारूपधरां देवीं दैत्यदर्पविनाशिनीं मूषकवानारूढां सिंहवाहनसंयुतां रिद्धिसिद्धिमहादेवी पूर्णसौभाग्यं देहि मे। कामेश्वरीं महालक्ष्मीं ब्रह्माण्डवशिकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यतिभानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रदस्थितां दुर्गारूपधरां देवीं दैत्यदर्पविनाशिनीं मूषकवानारूढां सिंहवाहनसंयुतां रिद्धिसिद्धिमहादेवी पूर्णसौभाग्यं देहि मे। कामेश्वरीं महालक्ष्मीं ब्रह्माण्डवशिकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यतिभानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रदस्थितां दुर्गारूपधरां देवीं दैत्यदर्पविनाशिनीं मूषकवानारूढां सिंहवाहनसंयुतां रिद्धिसिद्धिमहादेवी पूर्णसौभाग्यं देहि मे। कामेश्वरीं महालक्ष्मीं ब्रह्माण्डवशिकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यतिभानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रदस्थितां दुर्गारूपधरां देवीं दैत्यदर्पविनाशिनीं मूषकवानारूढां सिंहवाहनसंयुतां
वाहनसंयुतां रिद्धिसिद्धिमहादेवी पूर्णसौभाग्यं देहि मे। कामेश्वरीं महालक्ष्मीं ब्रह्माण्डवशिकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यतिभानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां। सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रदस्थितां दुर्गारूपधरां देवीं दैत्यदर्पविनाशिनीं मूषकवानारूढां सिंहवाहनसंयुतां रिद्धिसिद्धिमहादेवी पूर्णसौभाग्यं देहि मे। कामेश्वरीं महालक्ष्मीं ब्रह्माण्डवशिकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यतिभानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां। सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रदस्थितां दुर्गारूपधरां देवीं दैत्यदर्पविनाशिनीं मूषकवानारूढां सिंहवाहनसंयुतां रिद्धिसिद्धिमहादेवी पूर्णसौभाग्यं देहि मे। कामेश्वरीं महालक्ष्मीं ब्रह्माण्डवशिकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यतिभानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां। सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रदस्थितां दुर्गारूपधरां देवीं दैत्यदर्पविनाशिनीं मूषकवानारूढां सिंहवाहनसंयुतां रिद्धिसिद्धिमहादेवी पूर्णसौभाग्यं देहि मे। कामेश्वरीं महालक्ष्मीं ब्रह्माण्डवशिकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यतिभानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां। सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रदस्थितां दुर्गारूपधरां देवीं दैत्यदर्पविनाशिनीं मूषकवानारूढां सिंहवाहनसंयुतां रिद्धिसिद्धिमहादेवी पूर्णसौभाग्यं देहि मे। कामेश्वरीं महालक्ष्मीं ब्रह्माण्डवशिकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम्
उद्यति भानुसम्प्रभाम् कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवाम् सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रदस्थितां दुर्गारूपधरां देवीं दैत्यदर्पविनाशिनीं मूषकवानारूढां सिंहवाहनसंयुतां रिद्धिसिद्धिमहादेवी पूर्णसौभाग्यं देहि मे कामेश्वरीं महालक्ष्मीं ब्रह्माण्डवशिकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यति भानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रदस्थितां दुर्गारूपधरां देवीं दैत्यदर्पविनाशिनीं मूषकवानारूढां सिंहवाहनसंयुतां रिद्धिसिद्धिमहादेवी पूर्णसौभाग्यं देहि मे कामेश्वरीं महालक्ष्मीं ब्रह्माण्डवशिकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यति भानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रदस्थितां दुर्गारूपधरां देवीं दैत्यदर्पविनाशिनीं मूषकवानारूढां सिंहवाहनसंयुतां रिद्धिसिद्धिमहादेवी पूर्णसौभाग्यं देहि मे कामेश्वरीं महालक्ष्मीं ब्रह्माण्डवशिकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यति भानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रदस्थितां दुर्गारूपधरां देवीं दैत्यदर्पविनाशिनीं मूषकवानारूढां सिंहवाहनसंयुतां रिद्धिसिद्धिमहादेवी पूर्णसौभाग्यं देहि मे कामेश्वरीं महालक्ष्मीं ब्रह्माण्डवशिकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यति भानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां
शुभ लाभ प्रद स्थितां दुर्गा रूप धरां देवीं दैत्य दर्प विनाशिनीं मूषकवानारूढां सिंह वाहन संयुतां रिद्धि सिद्धि महादेवी पूर्ण सौभाग्यं देहि मे। कामेश्वरीं महालक्ष्मीं ब्रह्माण्ड वशीकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यति भानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रद स्थितां दुर्गारूपधरां देवीं दैत्यदर्प विनाशिनीं मूषकवानारूढां सिंह वाहन संयुतां रिद्धि सिद्धि महादेवी पूर्ण सौभाग्यं देहि मे। कामेश्वरीं महालक्ष्मीं ब्रह्माण्ड वशीकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यति भानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रद स्थितां दुर्गारूपधरां देवीं दैत्यदर्प विनाशिनीं मूषकवानारूढां सिंह वाहन संयुतां रिद्धि सिद्धि महादेवी पूर्ण सौभाग्यं देहि मे। कामेश्वरीं महालक्ष्मीं ब्रह्माण्ड वशीकारिणीं सिद्धेश्वरीं सिद्धिदात्रीं शत्रूणां भयदायिनीं रिद्धिदेवीं पीतवस्त्रम् उद्यति भानुसम्प्रभां कुलदेवीं नमामि त्वां सर्वकामप्रदां शिवां सिद्धिरूपेण देवी त्वां विष्णुप्राणवल्लभां कालीरूपधृताम् उग्रां रक्तबीजनिपातिनीं विद्यारूपधरां पुण्यां शुभलाभप्रद स्थितां दुर्गारूपधरां देवीं दैत्यदर्प विनाशिनीं मूषकवानारूढां सिंह वाहन संयुतां रिद्धि सिद्धि महादेवी पूर्ण सौभाग्यं देहि मे। प्रेम से बोलिए श्री गणेश भगवान की जय। रिद्धि सिद्धि माता की जय।